पावानश्च महिमातो जयाश्च पौरुकः पादोषेह भवत्पुनः ततोऽपि वङ्गग्रामशासनानसने अभिः ॐ कृपादोर्ध्वौरैपुरुषः पादोषेह भवत्पुनः ततोऽपि वङ्गग्रामशासनानसने अभिः ॐ श्रीमभूर्वस्वः वैद्युताभ्यो नमो नमः पञ्चामृस्नानं समर्पयामि पञ्चामृस्नानान्ते ॐ पयः पृथिव्यां पय ओपति गोपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः सदिशः सन्तु मह्यम् ॐ भूर्भुवस्वः पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदस्नानं समर्पयामि शुद्धोदस्नानान्ते दधिस्नानं समर्पयामि दधिप्रावणो अकारितं विष्णुर्षवायिनः सुरभिनो मुखाकरक्षण आयुगुंसितारिखत ॐ भूर्भुवस्वः दधिस्नानं समर्पयामि दधिस्नानान्ते घृतं स्नानं समर्पयामि ॐ घृतं घृतपावानः पिबताम् ॐ घृतं घृतपावानः पिबतां गर्जगः विदुषाः दिशः प्रदिश आदिशो विदुष विदुषो इन्द्रः स्वाहा ॐ भूर्भुवः घृतं निविचे घृतमसयो निविचे घृतमस रामः ॐ त्वमादय स्वाहा कृतं भवति हत्यम् ॐ भूर्भुवः स्वः घृताभ्यो नमो नमः विघ्नेश्वराय नमः लम्बोदराय नमः घृतं स्नानं समर्पयामि घृतं स्नानान्ते मधुस्नानं समर्पयामि ॐ मधुपातारितायते मधुचरन्तिसुन्दवः मारीर्णः सन्तोषधीः मधुरकामुतो वदो मधुपार्थिवद्गुण्डजः मधुजौरस्तुनः पिता मधुमानुवनस्पति मधुमा अस्तुपूर्वः मारीर्यावो भवन्तु नः भूर्भुवस्वः गङ्गणपतये नमः लम्बोदराय नमः एकदण्डाय नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शर्करास्नानं समर्पयामि ॐ अपाद्गुण्डसन्वयसगुं सूर्ये सन्तगुं समाहितम् अपाद्गुण्डसस्योजसगम्भो गृणामि क्रमं त्वया नगृहीतो सीदाय त्वां विशदगम् ॐ भूर्भुवः स्वः आवहितविद्युताभ्यो नमो नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते पञ्चामृस्नानं समर्पयामि ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सहस्रोतसः सरस्वती तु पञ्चधा सोते भवत्सरिता ॐ भूर्भुवस्वः गङ्गणपतये नमः ॐ यशोदानन्दनाय नमः बालकृष्णाय नमो नमः पञ्चामृस्नानं समर्पयामि पञ्चामृस्नानान्ते गन्धोदस्नानं समर्पयामि ॐ गन्धर्वसमाप्तिसमापशुः परिदधातो विश्वस्यादिश्यै यजमानस्य परिधीरस्य अग्निरीडीरितः ॐ गन्धद्वाराम्बुराधर्षामि कपुष्टान्तरिश्रीश्वरि सर्वभूतानां तामिहोपये प्रियम् गन्धोदस्नानं समर्पयामि चम्पकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योमुक्षीयमामृतात् ॐ भूर्भुवस्वः आवहितविद्युताभ्यो नमो नमः ॐ अगुंशुनाटे अगुंशोः विचतां परुधा परुः गन्धते सोमवतु मधुरसाय अच्युतः ॐ भूर्भुवस्वावहितविद्युताभ्यो नमो नमः तोमितीर्थस्नानं समर्पयामि शुद्धोदस्नानं समर्पयामि ये तीर्थानि प्रचरन्ति श्रिताः तानि सङ्गिरः तेषाद्गुं सहस्रयोजनेव धन्वानि तन्मते गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ॐ भूर्भुवस्वः गङ्गणपतये नमः गौर्यै नमः दुर्गमातृविद्यै नमो नमः वास्तुपुरुषाय नमः ॐ नवग्रहमण्डलदेवताभ्यो नमो नमः बालकृष्णाय नमः यशोदानन्दनाय नमः कृष्णाय नमः ॐ कृष्णाय नमो नमः शुद्धोदस्नानं समर्पयामि शुद्धोदस्नानान्ते वस्त्रं समर्पयामि हरिः ॐ इवाशुवाच परिवीतया गावत्रेयावन्दिजायमानः न्द्रिया च कवयो नियन्ति साध्यो मनसा देवयन्तः ॐ आवहितविद्युताभ्यो नमो नमः शुद्धोदस्नानं समर्पयामि शुद्धोदस्नानान्ते वस्त्रं समर्पयामि पुनः एकाग्निं जलं समर्पयामि यज्ञोपवीतं समर्पयामि हरिः ॐ ब्रह्मज्ञानं प्रथमं पुरकादशे मतः सुरजोगेन आवह प्रबुध्यामुपमा अत्यदिशाः तपस्य योनिं तपस्य विवः ॐ भूर्भुवस्वः यज्ञोपवीतं परमां पवित्रं
प्रजापतेया सहजां पुरस्तात् आयुष्यमग्रं प्रतिमोदशुभ्रां यज्ञोपवीतं बलमस्तु तेजः। ओम भूर्भुवस्वः श्रीमन्नारायणाय नमो नमः बालकृष्णाय नमो नमः यज्ञोपवीतं भूयामि पुनः एकात्मनीयं जलं समर्पयामि। हरिः ओम गन्धं समर्पयामि। हरिः ओम त्वां गन्धर्वाय तनस्वामिन्द्र बृहस्पतिः त्वामोखगे सोमो राजा विद्वान् यस्मादमुच्यत। गन्धद्वाराम्बुराधर्ष्यामि चतुष्टां करिष्णे ईश्वरे सर्वभूतानां सामिहोपहे प्रियं गन्धं समर्पयामि। गन्धाक्षरां समर्पयामि। हरिः ओम अच्छन्नमे मदं तव प्रिया अरुभत अश्वशोभत शोभानो दुर्ला नविष्ठयामतियोजान्द्रविन्द्रते हरि। हरिः ओम गन्धं समर्पयामि। गन्धाक्षरां समर्पयामि। ओम पुष्पं समर्पयामि। ओम ओखलिः प्रतिमोदध्वं पुष्पपतिः प्रसूवरे सजित्वरिवीरुधः पारिष्णवः माल्यादेवी सुगन्धेवी माल्यादेवी वै प्रभु मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ओम पूर्वस्व मण्डप आवाहयति देवताभ्यो नमो नमः। पुष्पं समर्पयामि। दुर्वाङ्कुरान् समर्पयामि। ओम काण्डात् परोहन्ति परुषः परुषस्वरे एवानो दुर्गे प्रतनुसहस्रेण शतेन च। ओम आवाहयति देवताभ्यो नमो नमः। दुर्वाङ्कुरान् समर्पयामि। कलशमध्ये तुलसीदलानि समर्पयामि। तुलसी सती शिवे पापहारिणि पुण्यपदे नमस्ते नमो देवी नारायणी प्रिये तुलसीदलानि समर्पयामि। हरिः ओम धूपमाग्रापयामि। ओम हरिः ओम तुलसीदलानि समर्पयामि। दुर्वाङ्कुरान् समर्पयामि। ज्ञानसौभाग्यचूरं समर्पयामि। हरिः ओम अहिर्वभोगैः पर्येति माहोजायां भेति परिबाधमानः हस्तनो वैनानि विद्वान् पुमान् गुंसं परिपातु विश्वत। अभिरं च गुडालं च शोभाचन्दनमेव च अभिरेणासितो देव यतः शान्ति प्रयच्छमे। ओम भूर्भुवः मण्डपावाहिनी देवताभ्यो नमो नमः। सौभाग्यचूर्णं समर्पयामि। गौर्यै नमः। ओम दुर्गादित्यै नमो नमः। षोडशमातृदित्यै नमो नमः। सिन्दूरं समर्पयामि। हरिः ओम सिन्दूरिव प्राध्वने शुभनाशो पातप्रवीयः पतयन्ति शवाः हृदस्तधारा अरुभो नवागीतास्थाभिरोर्मिभिः तेन्वमानः। सिन्दूरं शोभनं यत्तं सौभाग्यं सुखवर्धनं सुखदं कामदं चैव सिन्दूरं प्रतिगृह्यतां मां भूर्भुवस्वः। धूपम् आग्रापयामि। दीपकं च दर्शयामि। हरिः ओम चन्द्रमा मनसो जातचतोः तूर्जो अजायत सोऽसाद्वायुषकालस्य मुखात् बहिरजायत। ओम धूर्वसुधूर्वधूर्वान्तां धूर्वतं जोष्मान् धूर्वसुतं जम्बयन् धूर्वा देवानामसु कलितमधुं सप्लितमं पप्लितमं विशतमं देवहूतमं वनस्पतिरसो भूतो गन्धालयङ्गवितम् आग्रेयसदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि। दीपकं च दर्शयामि। करौ प्रक्षाल्यः जलेन चतुष्मण्डलं कृत्वा तन्मध्ये नैवेद्यं निधाय नैवेद्योपरि दृष्टिदोषेण तुलसीदलेन सम्प्रोक्ष्यः। हरिः ओम अन्यपदे नश्यनो दिव्यनदीवसुन्दरः प्रप्रदातारं कारिकत् ऊर्जन्नो देहि विपरे सञ्चतुष्पदे। ओम प्राणाय स्वाहा मुखानाय स्वाहा व्यानाय स्वाहा स्तनानाय स्वाहा भूर्भुवः प्रब्रह्मणे नमः। ओम भूर्भुवः स्वः ब्रह्मणे नमः।